अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। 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 अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण
सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः
तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा
दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते।
अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण
सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः
तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते।